दैव तन्नः फलिशैलाधिपयैव दैव भगवान् वेङ्कटयव दैव तन्नः श्रीश्रीनिवासः परदैव तन्नः श्रीश्रीनिवासः परमागजन्नः श्री सह परमा वक्ता करदल कमले सर्वदा धान लक्ष्मी दौर्दंडे वीरल हृदय सरसिजे घोलकार्यलक्ष्मी खड़गाग्रे शौर्य निषडगुणकराडम्बरे केतिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः त्वयतु विजयताम् सर्वसाम्राज्यलक्ष्मीः ईशानाम् जगदोऽस्य मे पतपतेर्विष्वास्पराम् प्रेयसीम् तद्भक्षस्थलनित्यवाचलति गाम् तत् शान्तिसंवर्धिनी पद्मालङ्कृतमानिपल्लवयताम् पद्मासनस्ताम् श्रियम् वात्सल्यायगुलाज्ज्वलाम् भगवतीम् वन्दे जगन्मातरम् ओम् कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दा शोभामानम् महीयते धान्यम् धनम् वशुम् बहुवत्रलाभम् शतसंवत्सरम् आयो शोभमानः कल्यामः अकालमृत्यहरणम् सर्वव्याधिनिवारणम् समनः सर्वापक्षयवरम् श्रीकृष्णाक्ष्वानः पादोदकम् पावनम् शुभम् कृष्णाजमासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय